त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंहारं एकबिल्वं शिवार्पितम् त्रिशाखैर्बिल्वपत्रै च अच्छिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पितम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनं अघोरपापसंहारं एकबिल्वं शिवार्पितम् सालग्रामेषु विप्रेषु तताकेवनकूपयोः यज्ञकोटिसहस्राणाम् एकबिल्वं शिवार्पितम् दन्तकोटिसहस्रेषु अश्वमेधशतानि च कोटिकन्याप्रदानेन एकबिल्वं शिवार्पितम् दन्तकोटिसहस्रेषु अश्वमेधशतानि च कोटिकन्याप्रदानेन एकबिल्वं शिवार्पितम् एकं च बिल्वपत्रै च कोटियज्ञफलं लभेत् महादेवेश्च पूजार्थं एकबिल्वं शिवार्पितम् काशीक्षेत्रे निवासं च कालभैरवदर्शनं गयाप्रयागमे दृष्ट्या एकबिल्वं शिवार्पितम् उमया सह देवेशं वाहनं नन्दिशङ्करम् मुच्यते सर्वपापेभ्यो एकबिल्वं शिवार्पितम् एकबिल्वं शिवार्पितम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंहारं एकबिल्वं शिवार्पितम् त्रिशाखैर्बिल्वपत्रै च अच्छिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पितम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनं अघोरपापसंहारं एकबिल्वं शिवार्पितम् सालग्रामेषु विप्रेषु तताकेवनकूपयोः यज्ञकोटिसहस्राणाम् एकबिल्वं शिवार्पितम् दन्तकोटिसहस्रेषु अश्वमेधशतानि च कोटिकन्याप्रदानेन एकबिल्वं शिवार्पितम् दन्तकोटिसहस्रेषु अश्वमेधशतानि च कोटिकन्याप्रदानेन एकबिल्वं शिवार्पितम् एकं च बिल्वपत्रै च कोटियज्ञफलं लभेत् महादेवेश्च पूजार्थं एकबिल्वं शिवार्पितम् काशीक्षेत्रे निवासं च कालभैरवदर्शनं गयाप्रयागमे दृष्ट्या
एक बिल्वं शिवार्पितम् उमया सह देवेशं वाहनं नंदिशंकरं मुच्यते सर्वपापेभ्यो एक बिल्वं शिवार्पितम् एक बिल्वं शिवार्पितम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंहारं एक बिल्वं शिवार्पितम् त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एक बिल्वं शिवार्पितम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनं अघोर पापसंहारं एक बिल्वं शिवार्पितम् सालग्रामेषु विप्रेषु तताके वनकूपयोः यज्ञकोटिसहस्राणाम् एक बिल्वं शिवार्पितम् दन्तकोटिसहस्रेषु अश्वमेधशतानि च कोटिकन्याप्रदानेन एक बिल्वं शिवार्पितम् दन्तकोटिसहस्रेषु अश्वमेधशतानि च कोटिकन्याप्रदानेन एक बिल्वं शिवार्पितम् एकं च बिल्वपत्रैश्च कोटियज्ञफलं लभेत् महादेवेश्च पूजार्थं एक बिल्वं शिवार्पितम् काशीक्षेत्रे निवासं च कालभैरवदर्शनं गयाप्रयागमे दृष्ट्या एक बिल्वं शिवार्पितम् उमया सह देवेशं वाहनं नंदिशंकरं मुच्यते सर्वपापेभ्यो एक बिल्वं शिवार्पितम् एक बिल्वं शिवार्पितम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंहारं एक बिल्वं शिवार्पितम् त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एक बिल्वं शिवार्पितम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनं अघोर पापसंहारं एक बिल्वं शिवार्पितम् सालग्रामेषु विप्रेषु तताके वनकूपयोः यज्ञकोटिसहस्राणाम् एक बिल्वं शिवार्पितम् दन्तकोटिसहस्रेषु अश्वमेधशतानि च कोटिकन्याप्रदानेन एक बिल्वं शिवार्पितम् दन्तकोटिसहस्रेषु अश्वमेधशतानि च
కోటి కన్యా ప్రదానేన ఏక బిల్వం శివార్పితం ఏకం చ బిల్వ పత్రై చ కోటి యజ్ఞ ఫలం లభేత్ మహాదేవేశ్చ పూజార్థం ఏక బిల్వం శివార్పితం కాశీ క్షేత్రే నివాసం చ కాలభైరవ దర్శనం గయా ప్రయాగమే దృష్ట్యా ఏక బిల్వం శివార్పితం ఉమయా సహ దేవేశం వాహనం నంది శంకరం ముచ్యతే సర్వ పాపేభ్యో ఏక బిల్వం శివార్పితం ఏక బిల్వం శివా